जय श्रीमन्नारायण। उत्तर अमेरिकायां अर्कन्सा नगरे बेंटनविल क्षेत्रे स्थित श्री रामानुजदास श्रीमन् वेणुगोपाल महोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। द्वितीयोऽध्यायः सांख्ययोगः षट् पञ्चाशत्तम श्लोकः। दुःखेषु अनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीः मुनिरुच्यते। ॐ गीताचार्यः श्रीकृष्णपरमात्मा अर्जुनसमेतम् अस्मान् ब्रह्मविद्यां बोधयति। परमात्मा आह, हे अर्जुन, स्थितप्रज्ञ अवस्था चतुर्धा विभक्ता, तेषु सर्वोपरि वशीकार अवस्था वर्तते। अत्र सविस्तरं वर्णितं मया पूर्वम्। सुखदुःखेषु परे एते वशीकार अवस्थायां समागच्छन्ति। साम्प्रतं स्थितप्रज्ञस्य द्वितीयस्तरं वदामि, या एकेन्द्रिय अवस्था इति ख्यातिम् अवाप्ता। इष्टानिष्टवस्तुप्राप्तौ नैव तुष्यन्ति न वा क्लिद्यन्ति एते। शरीरासक्तिः रागः इति उच्यते। आत्मा शरीराद् भिन्नः, आत्मलीनोऽयं रागरहितः भवति। रागरहितत्वात् भयरहित्वं, यतोहि आत्मकायज्ञानरहिते सति कोऽपि कुत्रापि हन्यात् इति भीतिः न भवति। भीतौ सति भयम् उत्पद्यते, भयकारणात् क्रोधः सञ्जायते। एषः क्रोधं नैव करोति। सुखदुःखरागभयक्रोधानां मूलकारणं शरीरासक्तिः अस्ति। परन्तु एषः स्थितप्रज्ञः आत्मा शरीरात् भिन्नमस्ति इति जानाति। एषः निरन्तरम् आत्मध्यानं करोति। सर्वोत्तमस्थितप्रज्ञावस्था यत् वशीकार अवस्था इति ज्ञायते, तत्र ते सुखदुःखरागभयक्रोधान् न जानन्ति एव। परन्तु एषः द्वितीयस्तरः स्थितप्रज्ञः नियत आत्मज्ञानलीनत्वात् सुखदुःखरागभयक्रोधादीन् सञ्जानन्नपि मनसा आत्मानं केन्द्रीकरोति। अतः एषा अवस्था एकेन्द्रिय अवस्था इति उच्यते। कारणं मनः आत्मध्यानेन चिन्तनेन च पूरितमस्ति। एवं भगवान् स्थितप्रज्ञस्य द्वितीय अवस्थां विवृणोति। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः अष्टादशे अध्याये पञ्चषष्टिश्लोकात् सप्ततिश्लोकेषु अष्टविषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् अष्टविषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत्
करिष्ये वचनं तव। इत्युक्ते हे कृष्ण भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविध साफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। प्रथमा प्रतिज्ञा, भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। द्वितीया प्रतिज्ञा, भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। तृतीया प्रतिज्ञा, भो श्रीमन्नारायण, यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। चतुर्थः संकल्पः, भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि, बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। पञ्चमो यत्, भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि, मामेकं शरणं व्रज, भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। षष्ठो संकल्पः, भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं मा शुच, कदापि अहं दुःखो न भवामि। सप्तमः संकल्पः, भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। अन्तिमः अष्टमः संकल्पः, भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। इदानीं परमात्मने एताः अष्टप्रतिज्ञाः वयं कृतवन्तः। यदि एवं वयम् अस्माभिः कृताः प्रतिज्ञाः पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये, यथा भवतः इच्छा तथैव आचरणं करिष्ये, भवतः एव सेवां करिष्ये। श्रीमन्नारायण, करिष्ये वचनं तव। इत्युक्ते श्रीमन्नारायण, यथा भवान् वदति तथैव करिष्यामि। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। दुःखेषु अनुद्विग्नमनाः, सुखेषु विगतस्पृहः, वीतरागभयक्रोधः, स्थितधीः मुनिरुच्यते। ॐ दुःखेष्वनुद्विग्नमनाः, सुखेषु विगतस्पृहः, वीतरागभयक्रोधः, स्थितधीः मुनिरुच्यते।
ओम श्रीमन्नारायण करिष्ये वचनं तव सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्त्वा वयं नारायणास्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवम् ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 भक्तैः सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 मण्डलं च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये। जय श्रीमन्नारायण।